हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 9मः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शब्दसाधुत्वचिन्तनम् इति प्रकरणम् अधीयमानम् अस्ति। अस्मिन् प्रकरणे अद्य पञ्चानां लेखानाम् अध्ययनं कुर्मः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 77-शततमः पाठः गन्ध इत्यस्य शब्दस्य समासेषु प्रक्रियासु ईकारादेशः कुत्र कुत्र भवति इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति। तत्र अष्टाध्याय्यां बहुव्रीहिसमासस्य विषये गन्ध इति शब्दस्य त्रिषु विषयेषु त्रिषु सन्दर्भेषु त्रिभिः सूत्रैः इकारादेशः उक्तः अस्ति। वस्तुतस्तु अयं विषयः समासप्रकरणस्य तद्धितप्रकरणस्य अपि विषयः, परन्तु तत्र गन्ध इति शब्दस्य प्रयोगानां विषये अपि किञ्चित् चिन्तनं कृतमस्ति। अतः अस्मिन् प्रकरणे अस्य अध्ययनं कुर्मः। तत्र सूत्रपाठे पञ्चमाध्यायस्य चतुर्थपादे 135, 136, 137 इति त्रीणि सूत्राणि यानि सन्ति, एतैः सूत्रैः गन्ध इति शब्दस्य बहुव्रीहिसमासे इकारादेशः भवति। इत्युक्ते गन्ध इत्यस्य स्थाने गन्धि इति इकारान्तः प्रयोगः श्रूयते। एतेषां त्रयाणाम् अपि सूत्राणां तथा च एतैः सूत्रैः सिद्धानां शब्दानाम् अत्र अस्मिन् लेखे अध्ययनं कुर्मः। तत्र इदं प्रथमं सूत्रं गन्धस्येदुत्पूतिषु सुरभिभ्यः। गन्धस्य इत्युक्ते गन्ध इति शब्दस्य इत् गन्धस्येद् इत्यत्र गन्धस्य इत् इति विग्रहः अस्ति, इकारादेशः भवति इति अर्थः। गन्ध इति शब्दस्य इकारादेशः भवति, बहुव्रीहिसमासे भवति। कुत्र कुत्र भवति? यत्र पूर्वपदं समासे विद्यमानं पूर्वपदम् एतेषु चतुर्षु विशिष्टं पूर्वपदं विद्यते। उत् इति भवेत्, पूति इति भवेत्, सु इति भवेत्, सुरभि इति भवेत्। अतः गन्धस्येदुत्पूतिषु सुरभिभ्यः इति सूत्रेण उत, पूति, सु, सुरभि इत्येतेषु किञ्चन पूर्वपदरूपेण विद्यते चेत् गन्धशब्दस्य इकारादेशः भवति। कानि उदाहरणानि? शोभनः गन्धः यस्यः सः सुगन्धिः इति भवति। सुगन्धः इति न भवति, सुगन्धिः इति भवति। सुगन्धिः वायुः। एवमेव उत्कृष्टः गन्धः यस्यः सः उद्गन्धिः। चत्वारः शब्दाः अत्र सन्ति, एतेषामेव अत्र उदाहरणानि दत्तानि सन्ति। पूति रोटन् इति अर्थः, पूतिगन्धिः, सुगन्धिः, सुरभिगन्धिः, सुरभिः इति गन्धः, नो चेत् शोभनः गन्धः यस्य सः इति आशयः। एते सर्वे शब्दाः विशेषणरूपेण प्रयुज्यन्ते। त्रिषु अपि लिङ्गेषु एतेषां प्रयोगः दृश्यते। सुगन्धिः वायुः इति पुल्लिङ्गे प्रयोगः अस्ति, सुगन्धिः लता इति स्त्रीलिङ्गे प्रयोगः अस्ति, मति शब्दवद्रूपाणि भवन्ति। सुगन्धि पुष्पं वारि शब्दवत् अत्र रूपाणि भवन्ति। अनेन प्रकारेण
एतेषु त्रिषु सूत्रेषु प्रथमं सूत्रं बहुव्रीहिसमासे विशिष्टं पूर्वपदं यत्र विद्यते तत्र गन्धशब्दस्य इकारादेशं ज्ञापयति। तत्र अस्मिन् सूत्रे व्याख्यानं पश्यामश्चेत् काशिकायां तत्र सिद्धान्तकौमुद्यामपि एकं वार्तिकं पाठितं वर्तते। अस्य वार्तिकस्य अपि अध्ययनम् अस्माभिः करणीयम्। किमस्ति इदं वार्तिकं? गन्धस्य इत्त्वे तदेकान्तग्रहणम् इत्युक्ते अत्र अनेन सूत्रेण गन्ध इति शब्दस्य यः इकारादेशः उक्तः अस्ति, गन्धस्य इत्त्वे यदा इकारादेशः अस्माभिः करणीयः तदा तत्र विशिष्टः विषयः विशिष्टः सन्दर्भः एव भवेत् इति अत्र वार्तिककारेण प्रतिपाद्यते। गन्धस्य इत्त्वे तदेकान्तग्रहणम् इति वार्तिकम्। यत्र पदार्थे यः कोऽपि पदार्थः अस्ति यस्य गन्धस्य विषये चिन्तनं क्रियते तत्र एकान्तग्रहणं भवेत् इत्युक्ते तत्र पदार्थे गन्धः अविभागेन indistinguishable from the object अविभागेन यत्र तत् गन्धः स्थितः अस्ति गन्धस्य पदार्थात् पृथक्करणं न शक्यं तत्रैव एतेषां शब्दानां प्रयोगः करणीयः इति अत्र वार्तिककारेण स्पष्टीकृतमस्ति। इत्युक्ते अनेन सूत्रेण सिद्धाः ये शब्दाः उद्गन्धिः, पूतिगन्धिः, सुगन्धिः, सुरभिगन्धिः एतेषां प्रयोगः कुत्र भवति वाक्ये इति चेत् केवलं तस्य पदार्थस्यैव निर्देशार्थम् एतेषां प्रयोगः करणीयः यत्र सः गन्धः पदार्थस्य अविभिन्नः घटकः इन्सेपरेबल पार्ट ऑफ दैट ऑब्जेक्ट इति अस्ति तस्मात् गन्धस्य पृथक्करणं नैव शक्यम्। अविभागेन स्थितस्य गन्धस्य निर्देशार्थम् एव इकारादेशः। यथा उद्गन्धिः नो चेत् सुगन्धिः वायु इति वदामः, सुगन्धि पुष्पम् इति वदामः, पुष्पात् तस्य गन्धस्य पृथक्करणं न शक्यम्। इदानीन्तनकाले शास्त्रे प्रगतिः अस्ति, तत्रापि भिन्नैः प्रकारैः पृथक्करणं क्रियते चेत् तत्रापि द्रव्यस्य पृथक्करणं भवति। You cannot separate out individual gandha, individual smell from the object. So तत्र गन्धस्य वस्तुनः पृथक्करणं न सम्भवति। अतः अत्र सुगन्धिः लता, सुगन्धिः वायुः इति प्रयोगः सङ्गच्छते। परन्तु यत्र सः गन्धः पदार्थात् सहजरूपेण सरलरूपेण पृथग् भवितुमर्हति, यथा कश्चन वणिग् अस्ति, आपणिकः अस्ति, सेल्स् पर्सन्, पर्फ्यूम् इण्डस्ट्री मध्ये कार्यं करोति, तत्र तस्य आपणे बहवः गन्धाः सन्ति, तेषां गन्धानां तेषां द्रव्याणां कश्चन गन्धः तस्य शरीरे अपि विद्यते, परन्तु सः आपणिकः सः वणिग् गृहं गत्वा स्नानं करोति चेत् तत्र गन्धः निर्गच्छति। So that gandha is not permanently attached to that person. अस्यां स्थितौ अत्र गन्धस्य पृथक्करणं शक्यम्, अतः सुगन्धिः आपणिकः इति प्रयोगः न भवति, तत्र इकारादेशः न भवति, केवलं सुगन्धः आपणिकः इत्येव सरलरूपेण प्रयोगः क्रियते। कः अर्थः? बहुव्रीहिसमासः तु अवश्यं भवति, परन्तु तस्मिन् समासे इकारादेशः कदा भवति इति चेत् तदेकान्तग्रहणं, यत्र गन्धस्य पृथग्रूपेण निष्कासनं पृथक्करणं न शक्यं तत्रैव इकारादेशः भवति। अत एव सुगन्धः आपणिकः द सेल्स् पर्सन्
सुगन्धः आपणः, इवन द शॉप, तत्र सुगन्धिः इति शब्दः न प्रयुज्यते, अपि तु सुगन्धः इत्येव शब्दस्य तत्र प्रयोगः भवति। अत्र अस्मिन् स्थले एतद् वार्तिकं यदुक्तमस्ति गन्धस्य इत्वे तदेकान्तग्रहणम्, तत्र एकान्तग्रहणम् इति शब्दस्य अर्थः इदानीं मया स्पष्टीकृतः। गन्धः एकान्तरूपेण अस्ति, तस्य पृथक्करणं न शक्यम् इति अर्थः अस्माभिः दृष्टः, परन्तु अस्य अर्थस्य विषये शास्त्रे मतान्तराणि सन्ति, मतभेदाः सन्ति। अस्मिन् वार्तिके विद्यमानः एकान्तः इति शब्दः कस्मिन् अर्थे प्रयुक्तः इत्यत्र मतद्वयं विद्यते। अस्माभिः एकं मतं प्रामुख्येन अत्र अधीतं, परन्तु किञ्चित् अपरं मतम् अपि तत्र विद्यते। तत्त्वबोधिन्यां तस्य निर्देशः कृतः दृश्यते। तत्रापि केचित्तु इति रूपेणैव निर्देशः कृतः अस्ति। सम् पीपल् से, केचन वैयाकरणाः वदन्ति, किं वदन्ति, तर्हि अत्र अस्मिन् वार्तिके एकान्त इति शब्देन स्वाभाविकत्वं विवक्षितम्। स्वाभाविकत्वम् इत्युक्ते सः गन्धः स्वभावरूपेण भवेत्, मूलरूपेण भवेत्। तत्र गन्धस्य पृथक्करणं शक्यम् उत अशक्यम् इति भिन्नः विषयः, तस्य चिन्तनं मास्तु, परन्तु सः गन्धः स्वाभाविकरूपेण भवेत्, आगन्तुकः एक्स्टर्नली इम्पोज्ड क्वालिटी इति न भवेत् इति आशयः। इदानीम् अयं क्लिष्टः शास्त्रविषयः अस्ति। युष्माकं पुस्तके अस्मिन् विषये किमपि अग्रे विवरणं न दत्तं, तत्र केवलम् अयं पक्षः उपस्थापितः अस्ति। तथा च केचन पण्डितः एतादृशं वदन्ति, वदेयुः नाम इति उक्त्वा सः विषयः तत्रैव त्यक्तः अस्ति। परन्तु एकवाक्येन इदानीं स्पष्टीकरोमि। यैः किञ्चित् न्यायशास्त्रम् अधीतं, तर्कसङ्ग्रहः किञ्चित् अधीतः, तैः प्रायेण इदं ज्ञायेत यत् गन्धः इति पृथिव्याः गुणः अस्ति, वायोः गुणः तु स्पर्शः इति अस्ति। अतः वायौ विद्यमानः गन्धगुणः स्वाभाविकः नास्ति, अपि तु आगन्तुकः अस्ति इति विचिन्त्य वायोः विषये अपि सुगन्धिः इति शब्दः न भवति। किमर्थं न भवति? तत्र वायौ केवलं स्पर्शस्य स्वाभाविकता, न हि गन्धस्य स्वाभाविकता, गन्धः तु आगन्तुकधर्मः एव इति उक्त्वा तत्र सुगन्धिः वायुः इत्यस्य अपेक्षया सुगन्धः वायुः इत्यस्यैव साधुत्वम् एतैः पण्डितैः मन्यते। अतः तत्त्वबोधिनीकारः एनं पक्षम् अपि उपस्थापयति। गन्धस्य इत्वे इति वार्तिके तदेकान्त इति शब्देन स्वाभाविकत्वमेव विवक्षितम्, आगन्तुकस्य गुणधर्मः न विवक्षितः इति उक्त्वा सुगन्धः वायुः इत्येव उचितः प्रयोगः इति केचन पण्डिताः वदन्ति। परन्तु पदमञ्जर्याम् इदानीम् अस्माभिः यः अधीतः पक्षः सः अपि उपस्थापितः अस्ति। अतः पदमञ्जरीकारः अत्र वदति केवलम् अविभागापन्नः लक्ष्यते। तत्र स्वाभाविकः गुणः अस्ति उत आगन्तुकः गुणः अस्ति इति चर्चा मास्तु, अपि तु अविभागः पृथक्करणस्य अभावः अस्ति इत्येव द्रष्टव्यम्। अतः अयमेव पक्षः पदमञ्जरीकारेण इत्थम् उक्तः अस्ति, न हि अयं गन्धः वायोः गुणः इति यः पूर्वपक्षः, तत्र इदम् उत्तरं मा भूतस्य गुणः, तेन तावद् अविभागापन्नः लक्ष्यते, एतावदेव च तदेकान्तत्वं विवक्षितम्। तदेकान्तत्व इत्यस्य केवलम् एषः एव अर्थः यत् पृथक्करणं शक्यम् उत न शक्यम् इति द्रष्टव्यम्।
तत्र स्वाभाविकः गुणः अस्ति उत्र आगन्तुकः गुणः अस्ति इत्यस्य चिन्तनं मास्तु इत्येव पक्षः पदमञ्जरीकारेण उपस्थापितः इत्येव च पक्षः अस्माभिः अपि अत्र अस्मिन् वार्तिके अस्य वार्तिकस्य अध्ययने दृष्टः। अनेन प्रकारेण एतेभ्यः त्रिभ्यः सूत्रेभ्यः प्रथमं सूत्रं गन्धस्येदुत्पूतिषु सुरभिभ्यः इति सूत्रेण सुगन्धिः, उद्गन्धिः, पूतिगन्धिः, सुरभिगन्धिः इत्येतेषु सर्वेषु शब्देषु अविभागेन स्थितस्य गन्धस्य निर्देशार्थम् इकारादेशः भवति, येन सुगन्धिः वायुः, सुगन्धिः लता, सुगन्धिपुष्पम् इत्येते प्रयोगाः सिद्ध्यन्ति। इति सर्वं केवलं प्रथमसूत्रस्य विवरणम्। अग्रे गच्छामः। तत्र तस्याम् एव आवल्यां द्वितीयं सूत्रं वर्तते अल्पाख्यायाम् इति। बहु सरलं सूत्रम् अल्पाख्यायाम्। गन्धः इति शब्दस्य अल्पम् इति अपि कश्चन अर्थः अस्ति। किञ्चित् न्यूनैः एव ज्ञायते, परन्तु अल्पम् इति अपि कश्चन अर्थः अस्ति। अतः अल्पम् अस्मिन् अर्थे यदा अयं शब्दः प्रयुज्यते तदा बहुव्रीहि समासे अल्पाख्यायाम् इति सूत्रेण इकारादेशः भवति। अतः यत्र गन्धशब्दः बहुव्रीहि समासे उत्तरपदरूपेण अल्पं, न्यूनं, लेशः इति अपि पर्यायशब्दः अस्मिन् अर्थे प्रयुज्यते, तत्र गन्ध इति शब्दस्य अल्पाख्यायाम् इति सूत्रेण इकारादेशः भवति। यथा भोजनमस्ति, तत्र लेशमात्रमेव घृतं, न्यूनम् अल्पमेव घृतं विद्यते, तर्हि घृतं गन्धम् अस्मिन् भोजने इति बहुव्रीहि समासः क्रियते, घृतगन्धिभोजनम्। तत्र घृत इति पूर्वपदं, गन्ध इति उत्तरपदं, तत्र इकारादेशः भवति, घृतगन्धिभोजनम् इति रूपं सिद्ध्यति। तत्र सूत्रे अपि अल्पाख्यायाम् इत्यत्र उच्यते अल्पाख्यायां यः गन्धशब्दः तस्य इकारादेशः भवति बहुव्रीहि समासस्य विषये। एवमेव क्षीरगन्धिपायसं, किञ्चिदेव क्षीरं विद्यते, सूपगन्धिः शाकः, किञ्चिदेव सूपं विद्यते इति आशयः। अल्पार्थकः यः गन्धशब्दः तस्य इकारादेशः इति अत्र द्वितीयस्य सूत्रस्य आशयः। तत्र गन्ध इति शब्दः अल्पम् इत्यस्मिन् अर्थे प्रयुज्यते इत्यस्य अनेकार्थसङ्ग्रहे विद्यमानः सन्दर्भः इत्यस्य वाक्यम् अपि अत्र पुस्तके दत्तमस्ति। गन्धः सम्बन्धलेशयोः गन्धकामोदगर्वेषु इति रूपेण हेमचन्द्ररविरचिते अनेकार्थसङ्ग्रहे लेश, किञ्चित्, न्यूनम्, अल्पम् इति अर्थः गन्धः इति शब्दस्य दीयते। अनेन प्रकारेण अस्माकं सूत्राणाम् आवल्यां विद्यमानं द्वितीयं सूत्रम् अल्पाख्यायाम् इत्यनेन अल्प इत्यस्मिन् अर्थे प्रयुक्तः यः गन्धशब्दः तस्य इकारादेशः भवति। तृतीयं सूत्रम् उपमानाच्च इति अपि सरलं सूत्रम्। उपमानपूर्वपदवाची यः बहुव्रीहि समासः तस्मिन् समासे विद्यमानस्य गन्धशब्दस्य इकारादेशः भवति। अतः यत्र बहुव्रीहि समासे उपमानवाची पूर्वपदम् अस्ति तत्र गन्ध इति शब्दस्य उपमानाच्च इति सूत्रेण इकारादेशः भवति। उदाहरणमेकं, चम्पकस्य गन्धः इव गन्धः अस्य।
उपमानम् अस्ति चेत् इव इति समासे नित्यं विद्यते, अतः चम्पकस्य गन्धः इव गन्धः अस्य, तत्र उपमा दत्ता अस्ति सः इत्यत्र चम्पक इति पूर्वपदं, गन्ध इति उत्तरपदम्, उपमानाच्च इति सूत्रेण इकारादेशः भवति, चम्पकगन्धिः धूपः, नो चेत् चम्पकगन्धि द्रव्यम् इति भिन्नाः प्रयोगाः भवितुम् अर्हन्ति। अत्र बहुव्रीहिसमासः एकेन वार्तिकेन दीयते, केवलं स्मरणे स्थापनीयम्, अर्थः नावश्यकः। सप्तम्युपमानपूर्वपदस्य बहुव्रीहिवाच्यः वाच उत्तरपदलोपः इति वार्तिकेन अत्र उपमानपूर्वपद बहुव्रीहिसमासः भवति। एतादृशे समासे कृते उपमानाच्च इति सूत्रेण इकारादेशः भवति। अतः अत्र त्रिषु अपि स्थलेषु वस्तुतः सूत्रद्वयमस्ति। बहुव्रीहिसमासः एकेन सूत्रेण अनेकमन्यपदार्थे इति डिफाल्ट् सूत्रं तत्र, अत्र तु एकं वार्तिकमस्ति, किञ्च इकारादेशः अन्येन सूत्रेण। अनेन प्रकारेण सूत्रद्वयस्य अत्र त्रिषु अपि विषयेषु उदाहरणेषु प्रयोगः अस्ति। अत्र उपमानाच्च इत्यत्र यथा चम्पकगन्धिः तथैव पद्मगन्धिः, उत्पलगन्धिः, कर्षगन्धिः इति भिन्नाः प्रयोगाः भवन्ति। उपमानवाचि पूर्वपदाद् अनन्तरं तस्मिन् बहुव्रीहिसमासे विद्यमानस्य गन्धशब्दस्य इकारादेशः इति अत्र आशयः। अनेन प्रकारेण अत्र अस्मिन् पाठे त्रिषु सन्दर्भेषु गन्ध इति शब्दस्य बहुव्रीहिसमासे इकारादेशः उक्तः अस्ति। आदौ तु विशिष्टेषु पूर्वपदेषु यथा सु, सुरभि, उत्, पूति इत्येतेषां विषये गन्धशब्दस्य इकारादेशः भवति। द्वितीयं तु अल्पार्थकस्य गन्धशब्दस्य इकारादेशः भवति। तृतीयं तु उपमानवाचि पूर्वपदस्य विषये तस्मिन् बहुव्रीहिसमासे गन्धशब्दस्य इकारादेशः भवति। अनेन प्रकारेण अस्मिन् पाठे गन्धशब्दस्य इकारादेशस्य विषये त्रयः विषयाः, त्रीणि सूत्राणि, तत्रस्थम् एकं वार्तिकं, तत्र विद्यमानानि च उदाहरणानि क्रमेण प्रोक्तानि वर्तन्ते। अत्रैव भवतां पुस्तके विद्यमानस्य 77-तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 67-तमः पाठः बहुवचनस्य प्रयोगः कुत्र कुत्र भवितुम् अर्हति इत्यस्मिन् विषये एकं नियमं पाठयति। तत्र सामान्यरूपेण एकस्य पदार्थस्य नो चेत् द्वयोः पदार्थयोः यत्र निर्देशः करणीयः तत्र बहुवचनं नैव प्रयोक्तव्यम्। व्याकरणरूपेण तादृशः प्रयोगः असाधुः अस्ति। यथा द्वयोः फलयोः पतनस्य निर्देशः फले पततः इत्येव करणीयः, फलानि पतन्ति इति न करणीयः। यदि द्वौ जनौ गच्छतः तर्हि युवां गच्छतः इत्येव वक्तव्यं, यूयं गच्छथ इति प्रयोगः न करणीयः। अतः भवत्सु विद्यमानाः ये जनाः सिंपल संस्कृतम् इत्यस्मिन् नाम्नि द्विवचनस्य स्थाने बहुवचनस्य प्रयोगं कुर्वन्ति, ते सर्वे इदानीं जानीयुः तत् सिंपल संस्कृतं नास्ति, राङ्ग् संस्कृतमस्ति। बहुवचनस्य प्रयोगः बहुवचनस्य विषये एव करणीयः, द्विवचनस्य विषये एकवचनस्य विषये बहुवचनस्य प्रयोगः न भवति। इति उक्ते, having said that, तत्र एकम् एव अपवादस्वरूपं सूत्रं वर्तते। एकः एव अपवादस्वरूपः नियमः तत्र वर्तते।
अस्मद् इति शब्दस्य विषये एकस्य निर्देशार्थं द्वयोः वा निर्देशार्थं विकल्पेन एकवचनस्य स्थाने द्विवचनस्य स्थाने वा बहुवचनस्य प्रयोगः अवश्यं साधुत्वं प्राप्नोति। अस्मदो द्वयोश्च इति प्रथमाध्याये द्वितीये पादे विद्यमानम् इदं सूत्रम्। अस्मदः यः अर्थः युष्मत् सर्वनाम्नः चिन्तनं मास्तु, केवलम् अस्मद् इति सर्वनाम्नः विषये एकत्वे द्वित्वे बहुवचनम् अन्यतरस्याम् इत्युक्ते विकल्पेन भवति। अतः अहं गच्छामि इत्यस्य स्थाने इत्यस्मिन्नेव अर्थे वयं गच्छामः इति वक्तुं शक्यते। हिंदी भाषायामपि दृश्यते, हम जा रहे हैं, ओनली फॉर इवन वन पर्सन तादृशः प्रयोगः दृश्यते। एवमेव अस्मत् इति शब्दस्य विषये अहं गच्छामि इत्यस्य स्थाने वयं गच्छामः, आवां पुनर्मिलाव इत्यस्य स्थाने वयं पुनर्मिलाम इति वक्तुं शक्यते। अतः द्वयोः जनयोः सम्भाषणं यत्र प्रवर्तते तत्र यद्यपि जनद्वयमेव अस्ति तथापि तयोः सम्भाषणे पुनर्मिलावः इत्यस्य स्थाने पुनर्मिलामः नो चेत् पुनर्मिलाम इति उच्यते चेत् न दोषाय। अस्मत् शब्दस्य विषये द्विवचनस्य एकवचनस्य स्थाने विकल्पेन बहुवचनप्रयोगः अनुमन्यते, परन्तु युष्मद् इत्यस्य स्थाने नो चेत् प्रथमपुरुषः अस्ति, फले पततः, तौ गच्छतः इत्येतेषु स्थलेषु बहुवचनस्य प्रयोगः नानुमन्यते। अत्र अपि अस्मद् शब्दस्य विषये अपि तत्र एकं वार्तिकम् अस्ति। तेन वार्तिकेन विशिष्टेषु स्थलेषु विशिष्टासु स्थितिषु अयं बहुवचनप्रयोगः निषिध्यते। तत्र किमुक्तमस्ति? सविशेषणस्य प्रतिषेधः। कः अर्थः? अहं गच्छामि इत्यस्य स्थाने वयं गच्छामः इति अवश्यं साधुत्वं प्राप्नोति, परन्तु तत्र अहं गच्छामि इत्यत्र कश्चन अन्यः शब्दः विशेषणरूपेण प्रयुज्यते। यथा अहं पण्डितः गच्छामि, अहं पटुः गच्छामि, अहम् उन्नतः गच्छामि, अहं मूर्खः गच्छामि, किमपि अन्यः शब्दः विशेषणरूपेण प्रयुज्यते तर्हि एकस्य द्वयोः वा स्थाने बहुवचनम् अनुचितम्। सविशेषणस्य विशेषणेन सह यत्र एकवचनं द्विवचनं वा प्रयुज्यते तत्र बहुवचनस्य प्रयोगः प्रतिषिध्यते। अतः पटुः अहं गच्छामि इत्यस्य स्थाने पटवः वयं गच्छामः इति प्रयोगः अनुचितः। केवलम् अहं गच्छामि इत्यस्य स्थाने वयं गच्छामः इति अवश्यं साधु, परन्तु पटुः अहं गच्छामि, उन्नतः अहं गच्छामि, पण्डितः अहं गच्छामि एतादृशेषु स्थलेषु अहं गच्छामि इत्यस्य स्थाने एकवचनविवक्षायां द्विवचनस्य वा विवक्षायां पट्टवः वयं गच्छामः इति प्रयोगः अनुचितः अस्ति। अत्र अस्मिन् लेखे अग्रे अस्मिन्नेव सन्दर्भे एकम् उदाहरणम् अपि तत्र स्थापितं वर्तते। चारुदेवशास्त्रिणा कृते वाक्व्यवहारादर्श इत्यस्मिन् ग्रन्थे इदम् उदाहरणम् उक्तमस्ति। तत्र वेदार्थदीपिका इति कश्चन ग्रन्थः, कात्यायनः वार्तिककारः अस्माभिः सर्वैः ज्ञायते। अनेन कात्यायनेन वेदानाम् एका अनुक्रमणिका, द इंडेक्स ऑफ वर्सेस इन द वेदा इति काचित् रचिता अस्ति। सर्वानुक्रमणी इति तस्याः नाम। सर्वेषां रुचानां क्रमेण आवली अनुक्रमणिका इति सर्वानुक्रमणी इति कात्यायनेन विरचितः ग्रन्थः। अस्य ग्रन्थस्य उपरि विद्यमाना व्याख्या
द कमेण्टरी ऑन द सर्वानुक्रमणी वेदार्थदीपिका इति तस्य नाम। षड्गुरुशिष्यः इति तस्याः रचयिता। अस्मिन् वेदार्थदीपिका इत्याख्ये ग्रन्थे इदं श्लोकद्वयं वर्तते। अत्र एकवचनस्य स्थाने बहुवचनस्य प्रयोगस्य विषये किञ्चित् उदाहृतम् अस्ति इति श्लोकद्वयम् अपि भवतां पुस्तके अन्ते विद्यते। एतयोः अर्थः तत्र दत्तः नास्ति, परन्तु झटिति स्पष्टीकरोमि। तत्र किमुच्यते अस्मिन् प्रथमे श्लोके? व्याख्येय अर्थबहुत्वेन बहुमानेन चात्मनः व्याख्यात्रा आत्मन्यथारोप्य बहुत्वं तु प्रयुज्यते। तत्र व्याख्यात्रा, द स्पीकर, व्याख्यात्रा बहुत्वं प्रयुज्यते। स्पीकर uses a बहुवचनम, व्याख्यात्रा बहुत्वं प्रयुज्यते। आत्मनः बहुमानेन, he treats himself as with a respect, with a बहुमान, and uses a बहुवचनम। एकम् उदाहरणं द्वितीये श्लोके दीयते। यथा हि, उदाहरणार्थं, निधिमासाद्य प्रयुञ्जानः, बहुधनं सम्प्राप्य यः बहुधनं प्राप्तवान् तस्य प्रयोगं करोति, उपयोगं करोति, सः किं वदति? एकः एव मनुष्यः अस्ति, तथापि सः वदति वयं समृद्धार्थाः, देवः अस्मासु प्रसीदति। अनेन प्रकारेण बहुषु स्थलेषु एकः अपि मनुष्यः बहुमानं मत्वा बहुत्वेन स्वस्य परिगणनं कृत्वा बहुवचनस्य प्रयोगं कर्तुम् अर्हति। तत्र भर्तृहरिणा विरचिते वैराग्यशतके अपि बहुप्रसिद्धः श्लोकः वयमिह परितुष्टा वल्कलैस्त्वन्दूकुलैः। तत्र सः यतिः अस्ति, राजानं प्रति किं वदति? वयम् इत्युक्ते अहम्, अहम् अत्र एकेन वल्कलेन तुष्टः अस्मि, तव कृते तु सिल्क् वस्त्रं दुकूलम् आवश्यकम्। अत्र अस्मिन् वाक्ये वयम् इह परितुष्टाः, सः एकः एव यतिः, राजानं प्रति एकस्य एव यतेः उक्तिः बहुमानगर्भिता। तत्र सः यतिः स्वं बहुमानेन मन्यते, बहुत्वेन परिगणयति, अतः तत्र बहुवचनं युज्यते इति सर्वं तत्र चारुदेवशास्त्रिणा विरचिते वाग्व्यवहारादर्शे उक्तमस्ति। एतद् एकवचनस्य द्विवचनस्य वा स्थाने बहुवचनस्य प्रयोगः कथं भवति इत्यस्य उदाहरणरूपेण भवतां पुस्तके अन्ते पाठितमस्ति। अत्रैव युष्माकं पुस्तके विद्यमानस्य 67-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 24-अधिकशततमः पाठः। मूर्च्छा इति शब्दे विद्यमानस्य चकारस्य विषये किञ्चित् ज्ञापयति। तत्र मूर्च्छा इति शब्दः अस्ति, मूर्च्छना इति अस्ति, मूर्च्छितः इति अस्ति, मूर्च्छति इति अस्ति। बहु प्रचलिताः एते सर्वे शब्दाः। एतेषु सर्वेषु शब्देषु सर्वत्र यद्यपि च च च इति श्रूयते, तथापि एतेषां सर्वेषाम् अपि मूले मूर्च्छा इति चकारं विना एव औपदेशिकः धातुः, मूलः धातुः विद्यते। धातुपाठे पश्यामश्चेत् मूर्छ इत्यत्र मूर्च्छा, तत्र मया लिखितमपि अस्ति, चकारः न दर्शितः अस्ति, मूर्छ नो चेत् मूर्च्छा इत्यत्र केवलं र, तदनन्तरं छ, तदनन्तरम् आकारः। अनेन प्रकारेण मूर्च्छा इति धातुः
तत्र मूलरूपेण उपदेशरूपेण, किं नाम उपदेशः? पूर्वजैः कृतः निर्देशः उपदेशः इति उच्यते। उपदेशस्वरूपेण विद्यमानः अस्ति। तत्र प्रक्रियायां च इति कथम् आगच्छति इति बहुभिः छात्रैः प्रश्नः पृच्छ्यते, चिन्तनं क्रियते। तत्र रेफात् परस्य छकारस्य अचोरहाभ्यां द्वे इति सूत्रेण विकल्पेन द्वित्वं भवति। मु र छ छ इति विकल्पेन द्वित्वं भवति। एतादृशे द्वित्वे कृते प्रथमछकारस्य खरिच इति सूत्रेण चर्त्वं भवति, चकारादेशः भवति। अनेन प्रकारेण प्रथमछकारस्य चकारादेशे कृते मूर्च्छा, मूर्च्छना, मूर्च्छितः, मूर्च्छति इत्येते शब्दाः सिद्ध्यन्ति। अतः अत्र विकल्पेन छकारस्य द्वित्वं, द्वित्वे कृते तु कंपल्सरी खरिच इति चकारादेशः, तत्र विकल्पः नास्ति। अनेन प्रकारेण एते शब्दाः सिद्ध्यन्ति। इदं द्वित्वं वैकल्पिकम्, अतः द्वित्वस्य अनुपस्थितौ चकारं विना मूर्च्छा, मूर्च्छना, मूर्छितः, मूर्च्छति इति रूपाणि अपि साधुनि एव ज्ञेयानि। एतानि अपि अवश्यं प्रयोक्तुं शक्यन्ते। तत्र व्याकरणं यैः छात्रैः किञ्चित् अधीतं, तेषां मनसि कश्चन एकः विषयः नित्यं विद्यते, यत्र यत्र च इति श्रूयते तत्र तत्र सः तुगागमेन सिद्ध्यति इति किञ्चित् चिन्तनम् अस्ति। छे च दीर्घात् ह्रस्वस्य पितिकृतितुकः इति सूत्राणि यैः अधीतानि तेषां मनसि एतद् अवश्यं भवेत् यत् चकारः अवश्यं तकारादनन्तरं श्चुत्वे कृते सिद्ध्यति। अतः आदौ तुगागमः भवेत्, तदनन्तरं श्चुत्वं भवेत्। परन्तु मूर्च्छा इति शब्दस्य विषये, मूर्च्छना, मूर्छिता एतेषां केषामपि विषये इदं नैव सङ्गच्छते। तत्र मूर्च्छा इति मूलः धातुः, तत्र छकारात् पूर्वं रेफः अस्ति, स्वरः नास्ति। अतः छे च नो चेत् दीर्घात् इत्येतयोः सूत्रयोः प्रसक्तिरेव न विद्यते। अतः तत्र तुगागमः नैव सम्भवति। अतः अत्र विद्यमानः छकारः द्वित्वनिर्मितः एव ज्ञेयः। So many people have asked me this question in the past that I want to emphasize this again and again. Atra tugagamaha nasti, atra rephasya upasthitau, rephad anantaram vidyamanasya chakarasya द्वित्वे कृते एव अत्र तस्य चर्त्वे कृते चकारः सिद्ध्यति। कुत्रचित् केषुचन धातुपाठ्येषु एतत् सर्वं त्यक्त्वा, इति सर्वं काम्प्लेक्स् अस्ति, क्लिष्टम् अस्ति इति उक्त्वा धातुपाठे एव मूर्छ इति चकारयुक्तः निर्देशः कृतः दृश्यते। इफ् यू ओपन् सम् बुक्स्, केषुचन पुस्तकेषु एतादृशं चकारेणैव निर्देशः कृतः अस्ति। तत्र अयं निर्देशः स्पष्टता प्रतिपत्त्यर्थम् एव ज्ञेयः। तत्र मूलः धातुः चकारेण युक्तः अस्ति इति न वक्तव्यं। स्पष्टता प्रतिपत्त्यर्थं छात्राणाम् अध्ययनं सुलभं भवेत् इति मत्वा चकारेण सह निर्देशः कृतः अस्ति इति आशयः। अनेनैव प्रकारेण धातुपाठे केषुचन स्थलेषु किञ्चित् कार्यं पूर्वमेव कृत्वा धातुनिर्देशः कृतः दृश्यते। यथा अत्र द्वित्वं तथा च चर्त्वं पूर्वमेव कृत्वा छात्राणाम् अध्ययनं सुलभं भवेत् इति हेतुना मूर्छ इति शब्दः चकारेण सह निर्दिष्टः अस्ति धातुः। तथैव केषुचन अन्येषु धातुषु अपि एतादृशं किञ्चित् कार्यं पूर्वमेव कृतं दृश्यते। अट्ट इति धातुः अस्ति, तत्र वस्तुतः अत्तिट्ट नो चेत् अद्दिट्ट इति मूलः धातुः, तत्र ष्टुत्वं क्रियते, तदनन्तरं निर्देशः कृतः वर्तते। ष्टुत्वे कृते तदनन्तरं चर्त्वं कृत्वा अद्दट्ट इत्यस्य सन्दर्भे तत्र
अट् इति निर्देशः कृतः वर्तते। एवमेव तुम्फ इति मकारः तत्र श्रूयते, तुम्फ, परन्तु तुन्फ इति नकारोपधः मूलः धातुः अस्ति। तत्र धातुपाठे अनुस्वारपरसवर्णं कृत्वा तुम्फ इति मकारघटितः प्रयोगः, मकारघटितः निर्देशः दृश्यते, परन्तु मूलरूपेण तु तुन्फ इति नकारयुक्तं रूपम् अस्ति। एतद् नकारयुक्तं रूपमस्ति, अतएव तुम्फित्वा तुफित्वा इति तत्र रूपद्वयं सम्भवति इति कश्चन शास्त्रविषयः अस्ति। नोपधात् थप्फान्ताद् वा इति कृदन्तप्रकरणे विद्यमानं किञ्चन सूत्रम्। अनेन सूत्रेण यस्य धातोः उपधायां नकारः अस्ति, अन्ते फकारः अस्ति, सो नोपधात् नकारः उपधायां तथा च फकारः अन्ते, यस्मिन् धातौ उपधायां नकारः विद्यते, अन्ते फकारः विद्यते, तस्य धातोः क्त्वा इति प्रत्ययस्य प्रक्रियायां क्त्वा प्रत्ययस्य किद् विकल्पः भवति। अतः किद् पक्षे अनिदितां हलोपधायाः किङिति नकारलोपः, तदभावपक्षे नकारलोपः अपि न भवति। अतः तुम्फित्वा इति अकित् पक्षे, तुफित्वा इति कित् पक्षे इति रूपद्वयं सम्भवति। एतत् सर्वं कथं शक्यम् इति चेत् नोपधात् थपान्ताद् वा इति सूत्रस्य तुन्फ धातोः विषये प्रयोगः वर्तते। एतादृशः प्रयोगः कथं सम्भवति इति चेत् तत्र नकारोपधः धातुः अस्ति, मकारोपधः नास्ति इति उत्तरम्। अनेन प्रकारेण धातुपाठे केषुचन स्थलेषु किञ्चित् परिवर्तनं कृत्वा अध्ययनस्य सौलभ्याय भिन्नरूपेण धातोः निर्देशः कृतः अस्ति, परन्तु तत्र मूलधातुः कश्चन अन्यः एव भवितुम् अर्हति इति छात्राणां मनसि, अध्येतॄणां बुद्धौ मनसि सर्वदा भवेत् इति आशयः अत्र उक्तः, स्पष्टीकृतः, निर्दिष्टः, उपस्थापितः वर्तते। अनेनैव प्रकारेण अत्र भवतां पुस्तके विद्यमानस्य 24अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 31अधिकशततमः पाठः यदा तथा च तदा इति द्वयोः शब्दयोः कथं वाक्ये प्रयोगः भवति इत्यस्मिन् सन्दर्भे किञ्चित् विवृणोति। तत्र आदौ यदा इति शब्दः, तदा इति शब्दः कथं सिद्ध्यति तत् पश्यामः। तद्धितप्रकरणे सर्वैकान्यकियत्तदः काले दा इति किञ्चन सूत्रमस्ति। बहु सरलं सूत्रम्, अध्ययनार्थं नास्ति, एकवाक्येन अर्थं वदामि। काले इत्युक्ते कालस्य निर्देशार्थं विशिष्टेभ्यः शब्देभ्यः दा इति प्रत्ययः भवति। केभ्यः शब्देभ्यः? सर्व, सर्व प्लस दा सर्वदा, सर्वस्मिन् काले इति अर्थः। एक, एकदा, किम, कदा, यत्, यदा, तत्, तदा। अनेन प्रकारेण यस्मिन् काले इत्यस्मिन् अर्थे कालवाची अयं प्रत्ययः, यस्मिन् काले इति निर्देशार्थं यद् इति शब्दात् दा इति तद्धितप्रत्ययः क्रियते, यदा इति शब्दः सिद्ध्यति। एवमेव तद् इति सर्वनाम्नः तस्मिन् काले इति निर्देशार्थं दा इति प्रत्ययः क्रियते, तदा इति रूपं सिद्ध्यति। एतयोः शब्दयोः नित्यसम्बन्धः वर्तते। इत्युक्ते वाक्ये यदा इति शब्दस्य प्रयोगः भवति चेत् तदा इति शब्दस्य प्रयोगः अवश्यं करणीयः। पुनरेकवारं वदामि, यदा
यदा शब्दः प्रयुज्यते तदा तदा शब्दः प्रयोक्तव्यः इति आशयः। परन्तु बहुभिः छात्रैः यदा तथा तदा इत्येतयोः शब्दयोः बहुषु स्थलेषु अनवधानेन अनुचितरूपेण प्रयोगः क्रियते, कृतः दृश्यते। तस्मिन् सन्दर्भे अत्र किञ्चित् अग्रे प्रतिपादितम् अस्ति। तत्र आचार्यैः किमुच्यते, यत्र द्वे क्रिये स्तः, द्वयोः अपि क्रिययोः समानकर्तृकत्वमस्ति इत्युक्ते उभयोः अपि क्रिययोः कर्ता समानः। रामः पठति, रामः पश्यति, समानकर्तृकत्वमस्ति। तादृशं समानकर्तृकत्वमस्ति। तत्र कालनिर्देशार्थं क्त प्रत्ययः, क्तवतु प्रत्ययः, शत्रुप्रत्ययः, शानच् प्रत्ययः अपि प्रयोक्तुं शक्यते। तादृशेषु स्थलेषु यदा नो चेत् तदा इत्येतयोः प्रयोगः नावश्यकः इति अत्र प्रतिपादितम् अस्ति। उदाहरणानि पश्यामः, स्पष्टं भवेत्। सरलमेव वाक्यम्, अत्र दोषः कुत्रापि नास्ति, केवलं वाक्यलेखनस्य प्रकारद्वयं निर्दिष्टमस्ति। यदा देवदत्तः अरण्यम् अगच्छत् तदा सः सर्पम् अपश्यत्। अस्मिन् वाक्ये यदा तदा एतयोः प्रयोगः अस्ति, सरलः एव, साधुप्रयोगः एव। परन्तु अस्मिन् वाक्ये क्रियाद्वयं वर्तते। अगच्छत् इति एका क्रिया, अपश्यत् इति अपरा क्रिया। उभयोः क्रिययोः कर्ता देवदत्तः इत्येव। अतः अत्र यदा देवदत्तः अरण्यम् अगच्छत् तदा सः सर्पम् अपश्यत् इत्यस्य स्थाने अरण्यं गतः देवदत्तः सर्पम् अपश्यत् द्वयोः वाक्ययोः मेलनं कृत्वा। पूर्वस्मिन् वर्गे अपि अस्माभिः दृष्टं, शत्रु तथा शानच् प्रत्यययोः प्रयोगेण द्वयोः वाक्ययोः मेलनं सम्भवति। अनेन प्रकारेण द्वयोः वाक्ययोः मेलनं कृत्वा अरण्यं गतः देवदत्तः सर्पम् अपश्यत् इति वाक्यं सिद्ध्यति। अत्र एतयोः द्वयोः अपि वाक्ययोः साधुत्वम् अवश्यमस्ति। यदा देवदत्तः अरण्यम् अगच्छत् तदा सः सर्पम् अपश्यत् इति अपि साधु, अरण्यं गतः देवदत्तः सर्पम् अपश्यत् इति अपि साधु। परन्तु यदा अरण्यं गतः देवदत्तः तदा सर्पम् अपश्यत् इति न वक्तव्यम् इति एव अत्र आशयः। यत्र क्त प्रत्ययः, क्तवतु प्रत्ययः, नो चेत् अग्रिमे उदाहरणे शत्रुप्रत्ययः अस्ति, एतेषु कश्चन प्रत्ययः कालस्य निर्देशं करोति, तत्र पुनः यदा तदा शब्दयोः प्रयोगः न करणीयः इति आशयः। Either you use yada tada or you use one of these four pratyayas to indicate a kala. Don't use everything together. यदा देवदत्तः काष्ठानि संगृह्णाति तदा सः ईश्वरं स्मरति इति साधु, नो चेत् काष्ठानि संगृह्णन् देवदत्तः ईश्वरं स्मरति, अत्र शत्रुप्रत्ययस्य प्रयोगः अस्ति। तृतीयम् उदाहरणं, यदा देवदत्तः पुस्तकं पठिष्यति तदा विषयं ज्ञास्यति। भविष्यति काले शत्रुप्रत्ययः अस्ति अत्र। पुस्तकं पठिष्यन् देवदत्तः विषयं ज्ञास्यति। अत्र पूर्वे वाक्ये, प्रथमे वाक्ये यदा नो चेत् तदा इत्यनेन कालस्य निर्देशः भवति। द्वितीये वाक्ये शत्रुप्रत्ययेन कालस्य निर्देशः भवति। तत्र द्वितीये वाक्ये यदा तदा शब्दयोः प्रयोगः न कर्तव्यः। यदा पुस्तकं पठिष्यन् देवदत्तः तदा विषयं ज्ञास्यति इति प्रयोगः न करणीयः इत्येव अत्र आशयः। परन्तु अत्र समानकर्तृकत्वम् इति विशेषः बिन्दुः अस्ति। द्वयोः क्रिययोः कर्ता समानः भवेत्। यदि तादृशः कर्ता समानः नास्ति तर्हि क्त, क्तवतु, शत्रु, शानच् इत्येतैः प्रत्ययैः सम्यक् रूपेण कालस्य निर्देशः न सम्भवति द्वयोः वाक्ययोः योजनार्थम्।
पृथक् पृथक् वाक्ये तु कालस्य निर्देशः अवश्यं भवति, परन्तु कालनिर्देशेन द्वयोः वाक्ययोः योजनं न सम्भवति। यत्र कर्ता समानः नास्ति तत्र तु अवश्यं कालनिर्देशार्थं यदा नो चेत् तदा इति शब्दः प्रयोक्तव्यः। अतः यत्र द्वयोः क्रिययोः कर्तारौ भिन्नौ, कृष्णः एकं करोति रामः अपरं करोति इति भिन्नकर्तृकत्वमस्ति, तत्र क्त, क्तवतु, शत्रु, शानच् आदिभ्यः कालनिर्देशः न सम्भवति। कालनिर्देशः इत्युक्ते योजनसमये पृथग्रूपेण तु अवश्यं शत्रुशानच् वर्तमानकाले, क्तवतु भूतकाले, परन्तु वाक्ययोः योजनसमये कालनिर्देशः न सम्भवति। अतः एतादृशेषु स्थलेषु शत्रु, शानच्, क्त, क्तवतु इत्येतेषाम् उपस्थितौ अपि यदा तदा शब्दयोः प्रयोगः करणीयः इति अत्र उदाहरणरूपेण निर्दिष्टमस्ति। यदा अहम् उत्थितः तदा सूर्यः उदितः आसीत्। अत्र उत्थापनक्रियायाः कर्ता अहम्, उदितः इति क्रियायाः कर्ता सूर्यः, अतः अत्र समानकर्तृकत्वं नास्ति। अतः अत्र उत्थितः, उदितः इति क्तप्रत्ययस्य उपस्थितौ अपि यदा तदा इत्येतयोः प्रयोगः भवति। यदा माता, दिस इज अ रॉन्ग एग्जांपल, यदा माता उक्तवती तदा बालकः श्रुतवान् इति भवेत्। नो चेत् यदा माता वदन्ती अस्ति तदा बालकः शृण्वन् अस्ति इति भवेत्। आई फिक्स दिस लाइन। तत्र यदा माता उक्तवती तत्र क्तवतु प्रत्ययः अस्ति, तदा बालकः श्रुतवान्, अत्रापि कर्तृकत्वं समानं नास्ति। वदति नो चेत् उक्तवती इत्यस्याः क्रियायाः माता इत्यत्र कर्तृकत्वं विद्यते, शृणोति इत्यत्र तु बालकः इति कर्ता। अतः अत्रापि यदा तदा एतयोः प्रयोगः अवश्यं भवितुम् अर्हति। अनेन प्रकारेण यदा तथा च तदा एतयोः शब्दयोः युगपत् प्रयोगः कालनिर्देशार्थं कुत्र करणीयः कुत्र च न करणीयः इत्यस्य भिन्नानि उदाहरणानि अस्मिन् पाठे निर्दिष्टानि सन्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 31-तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 34-तमः पाठः न इति प्रयोगस्य विषये किञ्चित् विवृणोति। तत्र न इति नकारस्य द्विवारणम् उच्चारणं मूलविषयस्य दृढीकरणार्थं क्रियते इति प्रमुखः बिन्दुः। रामः न गतः इत्युक्ते रामः अवश्यं गतः। रामः गतः इत्यत्र तु निश्चयः अस्ति, परन्तु रामः अवश्यं गतः इत्यत्र दृढीकरणमस्ति, इंडीड इति अर्थः अस्ति। अतः न इति प्रयोगः नकारस्य द्विवारणमुच्चारणं मूलविषयं दृढीकरोति। एकम् उदाहरणं काव्यालङ्कारसूत्रे पूर्वस्मिन् वर्गे अपि अस्माभिः दृष्टं। काव्यालङ्कारसूत्राणि इति वामनविरचितः ग्रन्थः, अलङ्कारशास्त्रस्य बहवः सिद्धान्ताः सूत्ररूपेण विरचिताः वर्तन्ते। तत्र तस्मिन् एव ग्रन्थे पञ्चमाध्यायस्य प्रथमपादस्य 9मम् इदं सूत्रं सम्भाव्यनिषेधनिवर्तने द्वौ प्रतिषेधौ इत्युक्ते न इति द्विवारं प्रयोगः सम्भाव्यनिषेधनिवर्तन। सो रामः गच्छति नो चेत् रामः गतः इति यदा अहं वदामि तदा कश्चन संशयः प्रायेण भवितुम् अर्हति। रियलि अवश्यं गतः वा
इति कश्चन प्रश्नः अपि मा भूत्। अतः सम्भाव्यनिषेधः, somebody might object, सम्भाव्यनिषेधस्य निवर्तनं, getting rid of possible objections, सम्भाव्यनिषेधस्य निवर्तनार्थं द्वयोः प्रतिषेधयोः प्रयोगः क्रियते। एकम् उदाहरणमपि दत्तमस्ति, समरमूर्धनि येन तरस्विना, तरस्विना इत्युक्ते वीरेण, येन वीरपुरुषेण न जितः इत्युक्ते अवश्यं जितः, देयर इज नो सेकंड थॉट सेकंड क्वेश्चन अबाउट इट, अवश्यं जितः। अतः न जितः इत्यत्र संभाव्य निषेधस्य निवर्तनार्थं द्विवारं प्रतिषेधवचनं प्रयुक्तं दृश्यते। अपरमपि एकम् उदाहरणम् अभिज्ञानशाकुन्तले प्रथमे अंके इदं वाक्यं वर्तते। So this king Dushyanta is just seeing Shakuntala, who is in her teenage but is dressed in just a valkala, a white colored cloth. तां दृष्ट्वा सः किं वदति? कामम् अननुरूपम् अस्याः वयसः वल्कलम्। A young girl like this should be actually dressed, should have lots of jewelry around her and so on, flowers and so on. But she is only wearing a single valkala. Kamam ananurupam asyaha vayasaha. That valkala does not suit her age. Kamam ananurupam asyaha vayasaha valkalam. But na punaralankara shriyam na pushyati. Even that single white colorless cloth also enhances her beauty to a million times. Na punaha alankara shriyam na pushyati. Na pushyati इत्युक्ते तद् वस्त्रं तस्याः काये तस्याः शरीरे अवश्यं ग्यारंटीड शोभते। न पुष्यति इत्यत्र पुनरेकवारं संभाव्य निषेधस्य निवर्तनार्थं द्वौ प्रतिषेधौ प्रयुक्तौ स्तः। इट इज एज इफ अ ज्युवेल और एज इफ एन अलंकार ऑन हर बॉडी। न पुनरलंकार श्रियं न पुष्यति, अवश्यं पुष्यति इति अर्थः। इदानीम् अत्रैव अभिज्ञानशाकुन्तले तस्मादनन्तरं तस्यैव सन्दर्भे राज्ञः एव मुखे कश्चन बहु रमणीयः श्लोकः संस्थापितः वर्तते। अ वेरी ब्यूटिफुल श्लोक बाय कालिदास। प्रायेण बहुभिः अयं श्लोकः ज्ञातः भवेत्। युष्माकं पुस्तके अयं श्लोकः नास्ति, but this is my one of all time favorite shlokas from Shakuntalam. So I'm going to take a luxury and explain this shloka in next 5-6 minutes. I don't lose a chance to explain such a beautiful shloka. So it's you can sing it in a very nice manner. Malini ityasmin chande asti. मराठी भाषा यैः ज्ञायते तत्र वदनि कवल घेता इति येन प्रकारेण गीयते तेनैव प्रकारेण अस्यापि गानं भवति। सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम्। This last line, Kimiva hi madhuranam mandanam nakrutinam, it has become Ajaramar line in Sanskrit literature. Tatra Rajnya kimuchyate jhatiti vadami. He says that if an object is originally beautiful, tatra padarthe vastuni manushye moola rupena saundaryam vartate chet, tesham samipe yat kimapi asti tena tasya saundaryasya vardhanameva bhavati. If the beauty is within you, anything that you wear will only enhance the beauty. Yatha pankajam kamalam tatra tadage asti tam pankajam paritah sarvatra kim vidyate pankaha vidyate shaivalam vidyate. It's all dirt, but that dirt itself enhances the beauty of the lotus. Sarasijam anuviddham shaivalenapi ramyam. Kimartham tad पंकजं तत् कमलं मूलरूपेण सुन्दरम् अस्ति, अतः शैवलेनापि तस्य सौन्दर्यं वर्धते। मलिनपपि हिमांशोः लक्ष्मलक्ष्मीं तनोति. The black spots on the moon, they will only enhance the beauty, the brightness of the moon. इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी.
In the same way, anenaiva prakarena iyam tanvi एकेन वल्कलेन अपि अधिकमनोज्ञा भासते. Her beauty significantly increases because she is beautiful in the beginning. Anything that she wears will only enhance the beauty. अनेन प्रकारेण अत्र तिसृषु पंक्तिषु त्रीणि उदाहरणानि सम्यक् रूपेण उक्त्वा चतुर्थायां पंक्तौ सः एकं सिद्धान्तं जनरल रूल प्रतिपादयति. किमिव हि मधुराणां मण्डनं नाकृतीनां. यदि मूलः पदार्थः सुन्दरः मधुरः अस्ति तर्हि तं परितः तस्य विषये यत्किमपि तदुपरि आकृतिरूपेण उच्यते तत्सर्वं तस्य माधुर्यं वर्धयति एव इति आशयः. मधुराणां मण्डनं, मण्डनम् इत्युक्ते भूषणं. मधुराणां किं भूषणं नास्ति, सर्वमेव तेषां भूषणम् इति अत्र आशयः. So this is one of the very beautiful shlokas. It has a deep, intense meaning. It can be sung very well. It is a typical example of Malini Chanda that you can remember, and it is a typical example of Arthantaranyasa. In the first three lines, a specific statement has been given. On the fourth line, a general statement has been told. So this is an example of Arthantaranyasa Alankara. So even while teaching Bhashapaka 1, I taught this particular shloka. This was actually there in your Bhashapaka 1 book, but I took this opportunity to explain this shloka once again. It is exactly in the same context of na that we were discussing right now. तत्र अन्यः अपि एकः लघुविषयः अस्मिन्नेव पाठे वर्तते. कुत्रचित् केषुचन स्थलेषु न इति प्रयोगेण निषेधस्यापि दृढीभवनं तत्र कृतं दृश्यते. Most of the cases it will be मूल विषयस्य दृढीकरणं, परन्तु केषुचन स्थलेषु निषेधस्य दृढीकरणं. यथा रामः उक्तवान् न गच्छामि अहं तत्र इति. यदि रामः उक्तवान् तर्हि अवश्यं गच्छामि इति अर्थः नास्ति. न गच्छामि अहं तत्र इति यदा रामः वदति तदा निषेधस्य दृढीकरणं भवति. एतादृशेषु स्थलेषु न इति वाक्यद्वयम् अस्ति इति स्वीक्रियते. अतः यत्र न इति एकस्मिन् एव वाक्ये प्रयोगः तत्र तु मूलविषयस्य दृढीकरणं, निगेशन ऑफ निगेशन, मूलविषयस्य दृढीकरणं. परन्तु यत्र न इति वाक्यद्वयं विद्यते तत्र निषेधस्य दृढीकरणम् इति आशयः अस्ति. अतः कुत्रचित् न इति प्रयोगेण निषेधस्य दृढीभवनं कृतं दृश्यते. तत्र वस्तुतः न इति वाक्यद्वयम् अस्ति. रामः उक्तवान् न फुल स्टॉप और कॉमा न गच्छामि अहं तत्र. अस्मिन् वाक्ये न तथा न गच्छामि इति द्वे भिन्ने वाक्ये स्तः. अनेन प्रकारेण एकस्मिन् वाक्ये विद्यमानः न इति शब्दः विषयस्य दृढीकरणं करोति, परन्तु वाक्यद्वयस्य रूपेण विद्यमानः न इति प्रयोगः निषेधस्य दृढीकरणं करोति इति आशयः अत्र अस्मिन् पाठे उक्तः वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य 34,100तमस्य पाठस्य अध्ययनं समाप्तम्. तत्र एकः प्रश्नः विद्यते. अचोरहाभ्यां द्वे इति सूत्रं विकल्पेन भवति, अतः मूर्च्छा मूर्च्छना इति शब्दाः अपि सिद्ध्यन्ति वा? अवश्यं सिद्ध्यन्ति. अत्र लिखितमस्ति मूर्च्छा इति धातुः, अत्र प्रत्ययस्य योजनेन मूर्च्छा मूर्च्छना मूर्च्छितः इति चकारं विना अपि रूपं सिद्ध्यति. इतोपि प्रश्नाः सन्ति चेत् अवश्यं प्रष्टुं शक्यन्ते. The Shabda Prakaranam, as I mentioned, is pretty easy. There were some sutras today here and there, but mostly the subject sessions are easy. From the next one, Samasa, the complexity is significantly going to increase. So Samasa and Uddeshya Videya Bhava, Lakaras,
are some of the extremely complex topics in your book. So my recommendation is, of course, I am nobody to give orders and so on. So my recommendation would be everybody who is interested in Sanskrit should memorize such a beautiful composition by Kalidasa. So I don't miss an opportunity to teach it every time, because every time I teach it, I get a different kind of joy. So this is a very beautiful shloka, and definitely they are some of the jewels that one should remember, just so that they come on our tongue at the appropriate time. So please, if you're interested, please go ahead and memorize this particular shloka. समापयामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि।